हरेः ॐ ॐ श्री जगद्गुरवे नमः। शुक्लाम्बरं धर्मस्वं सन्नोदं ध्यायेत विज्ञोपशान्तरे। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुसाक्षात् परं ब्रह्मस्मै श्रीगुरवे नमः। वीरब्रह्मललितं वीरप्रमं सूर्यगन्धां एकगणहरिं तत्परतरक्षां गोविन्दमासमेतं वसुन्ध्वजस्वरूपेण वीरब्रह्मं तस्मै श्रीगुरवे नमः। श्रीमान् गोत्रवस्यः कापट्यगोत्रवस्यः लक्ष्मीनामधेयस्यः कामेश्वरमहामयस्यः सह देवस्तैर्य विजयाभयायुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं पुत्रपुत्राभिवृद्ध्यर्थं धर्मार्थकामक्षपञ्चविधा फलपुरुषार्थसिद्ध्यर्थम् इति श्रीमाता गोविन्दमासमेत श्रीवीरब्रह्मदेवतार्पणोत्सवम् लक्ष्मीं सेवं छायातयां श्रीरङ्गरामेश्वरन् राजीवोतवन्तां लोकैकदीपाङ्कुरम् ॐ श्रीलक्ष्मीदेव्यै नमः। एवं तस्य